नमस्कारः स्वागतम् अत्र भवतां सर्वेषाम् अस्मिन् संस्कृतवार्ता प्रसारणे अहमस्मि सत्यप्रिया सम्प्रति अद्यतनवार्ताः पूर्वोत्तर राज्यस्य नागालैंडस्य द्विदिवसीय यात्रार्थं प्रस्थितेन प्रधानमन्त्रिणा अद्य दशदिवसावधे हॉर्नबिल समारोहस्य श्रीगणेशो विधास्यते हॉर्नबिल समारोहः नागालैंड राज्यस्य संस्कृति पर्यटनयोः विकासार्थम् आयोजितोऽस्ति विगत रात्रौ दीमापुरम संप्राप्तेन प्रधानमन्त्रिणा राज्यस्य 50तम राज्यत्व वार्षिक दिवस समारोहे अपि भागग्रहणं विधास्यते अनन्तरं असौ त्रिपुरा राज्यं गत्वा गोमती जनपदे पल्टाना नगरे वात्याधृत तापीयोर्जा परियोजनायाः द्वितीय चरणस्य उद्घाटनं विधास्यते इतः प्राक् प्रधानमन्त्री नरेन्द्र मोदी मणिपुरे संगाई समारोहं संबोधितवान् स्वीय संबोधने तेन कथितं यत् प्रशासनं मणिपुरस्य विकासाय कृतसंकल्पं वर्तते उत्तरपूर्वीय क्षेत्रं विकासस्य नूतन शिखराणि स्पृशेदिति प्रशासनस्य अभिलाषः इत्यपि असौ प्राभाषत तेन कथितं यत् पर्यटकानां आकर्षणार्थं उत्तरपूर्वीय क्षेत्रं अतीव समृद्धि सम्पन्नम् अस्ति राज्यस्य विकासाय केन्द्र प्रशासन पक्षतः सर्वसंभव सहायं समाश्वासितं तेन इम्फाले भारतीय जनता पार्टीति दलस्य कार्यकर्तृन् प्रति प्रधानमन्त्री प्राभाषत यत् आरक्षि विभागे उत्तरपूर्वीय क्षेत्र युवकानां प्रवेशाय केन्द्र प्रशासनम् एकस्यां विशिष्ट योजनायां कार्यरतम् अस्ति पेट्रोल इति वाहनेंधन तैल्यस्य मूल्ये एकनवति कार्षापणात्मिका अपचितिः डीजल शिला तैलस्य च मूल्ये चतुर्शीति कार्षापणम् अपचितिः विगतरात्रि प्रभृति संजाता इंडियन ऑयल कॉर्पोरेशन इति तैल निगमेन कथितं यत् अंतरराष्ट्रीय तैल्य मूल्येषु अपचयम् अनुसृत्य अयम् मूल्यः ह्रासः कृतः हरियाणा राज्ये द्वाभ्यां बालिकाभ्यां नारी शक्तेः भद्रं प्रदर्शनं कृतम् महाविद्यालयं प्रति एकेन बसवाहनेन गच्छन्तीभ्यां आभ्यां बालिकाभ्यां कदाचराद्योताः त्रयः युवकाः न केवलं विरोधपूर्वकं रुद्धाः अपि तु हठस्य त्यागं नैव कुर्वन्तः तेः युवकाः भृशं ताडितः अपि बसयात्रिभिः सहयोगो नैव कृतः इति घटनायाः दुःखप्रदः पक्षो वर्तते आरक्षिभिः कुलदीप मोहित दीपक नामानः एते युवकाः निगृहीताः जम्मू कश्मीरस्य झारखण्डस्य च विधानसभयोः निर्वाचनानां द्वितीय चरणस्य अन्तर्गतं प्राचाराभियानं ह्यः सायम् अस्तम् अगात् अस्मिंश्चरणे राज्यद्वयेष्वो मतदानं समारप्स्यते जम्मू कश्मीरे 18 झारखण्डे च 20 विधायकाः अनेन मतदानेन निर्वाचयिष्यन्ते मकाऊ मुक्त ग्रैंड प्री सुवर्ण बैडमिंटन स्पर्धायां भारतस्य पीवी सिंधुः स्वीय सिंहासनं रक्षितुं साफल्यम् अधिगतवती अन्तिमचक्रे द्वितीयवरेण्यता लब्धां कोरियादेशस्य किम होमिनं पराजित्य द्वितीयवारं पीवी सिंधुः अस्यां स्पर्धायां विजयश्रियं प्राप्तवती गोवा राज्ये 45तमस्य अंतरराष्ट्रीय भारतीय चलचित्र समारोहस्य इति श्रीः संजाता अभिनेत्री वहीदा रहमानः राकेश ओम प्रकाश मेहरा दिव्या दत्ता गायकः जुबिन गर्गः चेति समापन समारोहस्य प्रमुख आकर्षणत्वेन अवर्तन्त एकादश दिवसात्मके अस्मिन् समारोहे 75 देशानां प्रायशः 80-100 चलचित्राणां प्रदर्शनं जातम् अनेन सहैव सम्पन्नताम् आप्नोति संस्कृतवार्ता प्रसारणमेतत् श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः भवेत् तावत् शुभमङ्गलम्